श्रीमद् वाग्भट विरचितम् अष्टाङ्गहृदयम् सूत्रस्थानम् आयुष्कामीय अध्यायः। श्लोकः। तेभ्योऽति विप्रकीर्णेभ्यः प्रायः सारतरोच्चयः क्रियते अष्टाङ्गहृदयम् नातिसंक्षेपविस्तरम्। समासः। सारतरोच्चयः सारतराणाम् उच्चयः अति विप्रकीर्णेभ्यः अतिशयेन विशेषण प्रकर्षेण च किरणेभ्यः अतिसंक्षेपविस्तरम् अतिशयेन संक्षेपविस्तरम्। अष्टाङ्गहृदयम् अष्टानाम् अङ्गानां हृदयम् इव। संधिः। तेभ्यः प्लस अतिविप्रकीर्णेभ्यः विसर्ग संधि। क्रियते प्लस अष्टाङ्गहृदयम् पूर्वरूप संधि। अष्टाङ्गहृदयम् प्लस न अनुस्वार संधि। न प्लस अतिसंक्षेप विस्तरम् सवर्ण दीर्घ संधि। संधि इनसाइड समासः। सारतर प्लस उच्चयः गुण संधि। अंतर्लिंग विभक्ति वचनानि। अतिविप्रकीर्णेभ्यः अकारांत पुल्लिंग पंचमी विभक्ति बहुवचनम्। अतिसंक्षेप विस्तरम् अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्। अष्टाङ्गहृदयम् अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्। सारतरोच्चयः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्। प्रायः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्। तेभ्यः तत्शब्द पुल्लिंग पंचमी विभक्ति बहुवचनम्। विशेषण विशेष्य। विशेषण नातिसंक्षेपविस्तरम् विशेष्य अष्टाङ्गहृदयम्। विशेषण अतिप्रकीर्णेभ्य विशेष्य तेभ्य। पदार्थः। प्रायः जनरली। तेभ्य फ्रॉम देम। क्रियते इज मेड क्रियापदम्। न नोट। संक्षेप कंसाइज। विस्तरम एलाबोरेट। अति मोर और वेरी। अति विप्रकीर्ण टू इंट्रिकेट। अन्वयः। अतिविप्रकीर्णेभ्यः तेभ्यः प्रायः सारतरोच्चयः न अतिसंक्षेपविस्तरम् अष्टाङ्गहृदयम् क्रियते। अर्थः। Collecting the better subject matters from those largely and specifically spread text, the Ashtanga-hridayam which is not so concise or described is made. धन्यवादः।